कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनं यया स्पष्टमष्टविधयोगचर्यया पुष्टयाशु तव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढदादिभिर्यमैः आप्लवादिनियमैश्च पाविदाः कुर्महे दृढममीसुगासनं पङ्कजाद्यमभिवा भवत्पराः कारमन्दरनुचिन्त्य सन्दतं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयाददाबहृत्यास्महे भवदुपासनोन्मुगाः अस्फुटेव भूषिते प्रयत्नतो धारयेम दिशणां मुहुर्मुहुः तेन भक्तिरसमन्दरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वद्वपुःसुचिरशीलनावशाद् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताहृदात्मनां सान्द्रमोदरस्वरूपमान्दरं ब्रह्मरूपमयि तेव भासते तुल्समाधिविजये तु यः पुनर्मंशुमोक्षरसिगक्रमेण वां योगवश्यममिलं षडाश्रयैः उन्नयत्यजसु शून्ययाशनैः लिङ्गदेहमपि सन्ध्यजन्नतो लीयते त्वयि परे निराग्रहा ऊर्ध्वलोककुतुकीतुमूर्धदः सार्धमेव करणैर्निरीयते अग्निवासरवलर्क्षपक्षगैः उत्तरायणजुषा च दैवदैः प्रापितोरविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते अर्चिरादिगतिमेदृशीं व्रजन् विच्युतिं न भजते जगत्पदे सच्चिदात्मक भवद्गुणोदयान् उच्चरन्दमनिलेश पाहि माम्।